सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाय भवे भवस्त्वमान् भवोद्भवाय नमः कामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रधानाय नमः भूतनमनाय नमो मनोन्मनाय नमः श्री आदित्याम्बिका गणनाथ महाविष्णुसहितमृत सोमेश्वराय नमो नमः इति फलरस स्नानं समर्पयामि फलरसस्नानं समर्पयामि फलरसस्नानानन्तरं शुद्धोदकम् ॐ अवशिष्टान् पूज्येत धारणामहे